अथ दशविधि स्नान भस्मस्नानम्। ओं प्रसद्य भस्मनाजोनिम पश्च पृथिवीमग्ने सगं सृज्यमात्रभीष्टवां ज्योतिष्मान् पुनरासद। यथा अग्निर्दहते सर्वं तृणकाष्ठादिसञ्चयं तथा मे दहते पापं कुरु भस्म शुचे शुचिं। मृत्तिका स्नानम्। ओं अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्याञ्च मे अजसश्च मे श्यामाञ्च मे लोहाञ्च मे सीसाञ्च मे रपुच मे यज्ञेन कल्पन्ताम्। अश्वक्रान्ते रथकान्ते विष्णुकान्ते वसुन्धरे उद्धृतासि वराहेण कृष्णेन शतबाहुना। मृत्तिके हर मे पापं यन्मया दुष्कृतं कृतं। मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता। गोमयस्नानम्। ओं ईडैरान्ते हव्ये काम्ये चन्द्रे ज्योते अदिते सरस्वते महि विश्रुते। एताते अग्नये नामानि देवेभ्यो मा सुकृतं ब्रूतात। गोमये वसते लक्ष्मीः पवित्रां सर्वमङ्गलं। स्नानार्थं संस्कृतं देव पापं मे हर गोमय। पञ्चगव्यस्नानम्। ओं पयसो रूपं यद्यवादग्नो रूपं कर्कन्दूनि। सोमस्य रूपं वाजिनगो सोमस्य रूपमामीक्ष्य। गोमूत्रं गोमयं क्षीरं दधि सर्पैः कुशोदकं। सर्वपापविशुद्ध्यर्थं पञ्चगव्यं पुनातु माम्। घोरजस्नानम्। ओं तस्मादश्वा अजायन्त जे केचोभयादतः गावो हजग्निरेतस्मात् अजावयः। गवां क्षूरेण निर्धूत यद्रेणो गगने गतां शिरसा तेन संलेप्यो महापातकनाशनम्। सप्तधान्यस्नानम्। ओं व्रीहश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मोदगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे अण्वश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम्। धान्योषधिर्मनुष्याणां जीवनं परमं श्रुतं। तेन स्नानेन देवेश मम पापं व्यपोहतु। ओं व्रीहयवाश्च गोधूमा मुद्गामाशाः प्रियङ्गवाः। तिलेः सह इदं पुण्यं पवित्रं तत् पुनातु माम्। फलस्नानम्। ओं जाः फले निर्जा अफला अपुष्पाजाश्च पुष्पिणीः। बृहस्पति प्रशोस्तास्थानो वञ्चन्त्वगंहसः। वनस्पतिरसो दिव्यः फलपुष्पव्रतः सदा। तेन स्नानेन मे देव पुण्यं फलम् अनन्तकम्। सर्वौषधिस्नानम्। ओं जा ओषधेः प्रतिमोदध्वां पुष्पवतेः प्रसूवरेः। अश्वा इव सजित्वरिर्विरुधः पारैष्ण्वः। औषध्यः सर्ववृक्षाणां तृणगुल्मलतास्तु याः दुर्वासर्षपसंयुक्ताः सर्वौषध्यः पुनातु माम्।
हिरण्यस्नानं मह ॐ नतद्रक्षा घोषीन पिशाचाश्चरन्ति देवानामोजः प्रथमजगं अयेतत् जो बिभर्ति दाक्षायणगं हिरण्यकं सदेवे कुकृणुते दीर्घमायुः समनुखे कुकृणुते दीर्घमायुः हिरण्यगर्भगर्भस्थं हेमबीजमभिवावसोः अनन्त्यपुण्यफलदं मम पापं व्यपोहतु कुशोदकस्नानं महं नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवृक्षतायोखदीनां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नम उच्चैर्गोखाय क्रन्दयते पतीनां पतये नमः कुशमूले स्थितो ब्रह्मा कुशमध्ये जनार्दनः कुशाग्रे शङ्करः प्रोक्तः तेन नश्यन्तु पातकाम् इति दशविधिस्नानं महं शुद्धोदकस्नानं महं तीर्थावानं महम्।